श्रीगुरुभ्यो नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं वन्दे जगद्गुरुम्। ओं श्री परमात्मने नमः। श्री वेदव्यासमहर्षिणे नमः। श्रीमद्भगवद्गीता द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चापक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्यायुक्त उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। एतक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थमचलं ध्रुवं संनियेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्यैव योगेन मां ध्यायन्तमुपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् प्रार्था मय्यावेशितचेतसां मय्येव मनातस्व मयि बुद्धिं निवेशयसि मय्येव तवोर्धं न संशयः अथ चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनुञ्जय। ये तु सर्व अभ्यासेऽप्यसमर्थोऽपि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अदैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ध्यानज्ञानं विशिष्टते ध्यानार्ककर्मफलत्यागः त्यागाच्चान्तिरनन्तरम्। अद्वैष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनोबुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयद्वेगैः मुक्तो यश्च मे प्रियः। अनपेक्षः सुतिर्दक्षः उदासीनो गतव्यदः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न चोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यश्च मे प्रियः। चमच्चत्रौ च मित्रे च तथा मानावमानयोः शीतोष्णसुखदुःखेषु शमस्सङ्गविवर्जितः तुल्यनिन्दास्मृतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमपि भक्तिमान् मे प्रियो नरः। ये तु धर्मामृतमिदं यदोक्तं पर्युपासते श्रद्धदाना मत्परमा भक्तास्तेतीव मे प्रियाः। ओं तदस्तिः श्रीमद्भगवद्गीतोपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। ओं शान्ति शान्ति शान्तिः। श्रीकृष्णार्पणमस्तु।